నమస్కారం. ఈరోజు చంద్రగ్రహ స్తోత్రం. దదిశంఖతుషారాభం క్షీరోధార్ణవ సంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం. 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 దదిశంఖతుషారాభం క్షీరోధార్ణవ సంభవం దదిశంఖతుషారాభం క్షీరోధార్ణవ సంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం. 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 నమస్కారం. ఈరోజు చంద్రగ్రహ స్తోత్రం. దదిశంఖతుషారాభం క్షీరోధార్ణవ సంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం. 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 దదిశంఖతుషారాభం క్షీరోధార్ణవ సంభవం
नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं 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 दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं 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 दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। నమస్కారం. ఈరోజు చంద్రగ్రహ స్తోత్రం. దధిశङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं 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 क्षीरोधार्णवसम्भवं
ददिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं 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 ददिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। నమస్కారం. ఈరోజు చంద్రగ్రహ స్తోత్రం. దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం క్షీరోధార్ణవసంభవం నమామి శశినం సోమం శంభోర్మకుటభూషణం దదిశంఖతుషారాభం क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं ददिशङ्खतुषाराभं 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 क्षीरोधार्णवसम्भवं ददिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं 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 ददिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। నమస్కారం. ఈరోజు చంద్రగ్రహ స్తోత్రం. దదిశంఖతుషారాభం क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं ददिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं ददिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं ददिशङ्खतुषाराभं
क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं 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 क्षीरोधार्णवसम्भवं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं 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 दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। నమస్కారం. ఈరోజు చంద్రగ్రహ స్తోత్రం. దధిశङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं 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 क्षीरोधार्णवसम्भवं
नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं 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 दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम्।